वेद पुष्पवान् विजावाहन् प्रथमान् भवति अग्रभावापां पुष्पवान् विजावाहन् प्रथमान् भवति स एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति यो अग्नेरायतनं वेद आयतनवान् भवति आपो वै अग्नेरायतनम् आयतनवान् भवति स एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति स एवं वेद योपामायतनं वेद आयतनवान् भवति अथो वै सपन्नवामायतनम् आयतनवान् भवति योमशतवदायतनं वेद आयतनवान् भवति आपो वै अंशतवदायतनम् आयतनवान् भवति स एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमावापामायतनम् आयतनवान् भवति यच्चन्द्रमसायतनं वेद आयतनवान् भवति आपो वै चन्द्रमसायतनम् आयतनवान् भवति स एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणाम् आयतनं वेद आयतनवान् भवति आपो वै नक्षत्राणाम् आयतनम् आयतनवान् भवति स एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति स एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति स एवं वेद योः सुनावामनिष्ठितां वेद प्रत्येव तिष्ठति राजाधिराजाय प्रत्यक्षसायिने नमो वयं वै श्रवणाय विद्महे तमे कामां कामकामाय मह्यं माहेश्वरो वै श्रवणाय कवेराय श्रवणाय महाराजाय नमो वेदोपनिषदं समर्पयामि।